जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम, लोकतंत्र का सिस्टम। मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन, ऐसा नया कनेक्शन। मतदाता जंक्शन, हैशटैग मतदाता। फर्स्ट टाइम वोटर तुम जागरूक रहना, वोटर बनो तुम, बस इतना है कहना। वोटर्स हेल्पलाइन ऐप डाउनलोड कर लो, फॉर्म 6, फॉर्म 6, फॉर्म 6 भर लो, वोटर लिस्ट में नाम एनरोल कर लो। नमस्काराः श्रोतारः। अद्यतनकार्यक्रमे वयं प्रथमवारं ये मतदानं कुर्वन्ति तेषां मतदातॄणां विषये चर्चां करिष्यामः। युवा, किं भवद्भिः कदापि अस्मिन् विषये अवधानं दत्तं यत् अस्मिन् शब्दे कियान् प्रवाहः, कियती ऊर्जा चास्ति? सम्भवतः अत एव अस्य शब्दस्य विपरीतवर्णक्रमः वायु इति अस्ति। एकस्य यूनः जीवने सर्वं नवीनमेव भवति। ऊर्जायाः आधिक्यं, परन्तु अनुभवस्य न्यूनता। अद्य वयं तां न्यूनतां ज्ञानस्य आर्द्रतया दूरीकर्तुं प्रयत्नं करिष्यामः तथा च ज्ञास्यामः एकस्य नूतनमतदात्री निर्माणस्य प्रक्रियां, तामपि कथायाः माध्यमेन। चलेम तावत् सौम्यायाः गृहम्। अरे सौम्ये, त्वम् अधुना पर्यन्तम् अत्रैव स्थितासि। अतिथीनाम् आगमनस्य समयः सञ्जातः भो, सज्ज भवतु। तथा च अद्य केवलं भवती एव सम्पूर्णे समारोहे आकर्षणकेन्द्रीभूता भवेत्। अम्ब, जन्मदिनमेव तु अस्ति। जन्मदिनं तु प्रतिवर्षमागच्छति। तत्तु अवश्यम् आगच्छति, परन्तु एतत् भवत्याः 18तमं जन्मदिनम् अस्ति। जनाः जानीयुः यत् भवती अधुना बाला नास्ति। जनाः तु ज्ञातवन्तः एव। मम कृते किमपि उपहारत्वेन आनीतवती वा रिक्तहस्ता एव समायाता? आम् आम्, आनीतवती। फॉर्म् 6 इति अस्ति मम पार्श्वे। किं किम् इदमपि उपहारम्? अरे, अद्य तु अलङ्कारिकवस्तु आनेतव्या आसीत्। पितृव्ये, भवती न जानाति, इदमपि अलङ्कारस्य वस्तु एव अस्ति। अस्तु, कम् अलङ्करोति एतत्? देशम्। किम्? आम् पितृव्ये, मतदातृसूचौ अर्थात् इलेक्टोरल रोल इत्यत्र नाम्नः समावेशाय एतत् प्रपत्रं पूर्यते। देशस्य प्रत्येकं नागरिकः यः 18 वर्षीयः सञ्जायते, अस्य प्रपत्रस्य माध्यमेन मतदाता भवितुम् अर्हति। अहो, एतस्य अर्थः इदानीम् अहमपि मतदानं कृत्वा मतदात्री भविष्यामि। सत्यं सौम्ये। शीघ्रं कथय अञ्जु, मया एतत् प्रपत्रं कथं पूरयितव्यम्? कथयामि, शृणु। केवलम् एतस्मिन् स्वस्य कानिचन महत्त्वपूर्णविवरणानि पूरयतु, अथ च प्रपत्रेण सह स्वच्छायाचित्रं, पत्रसङ्केतप्रमाणं, जन्मप्रमाणपत्रस्य च प्रतिलिपिं योजयतु। अवगतं वा? तत्तु सम्यक्, परन्तु कार्यालयं तु गन्तव्यमेव भविष्यति। सङ्गणकीययुगे एवं कथं वदसि सौम्ये? कुत्रापि न गन्तव्यं, सर्वं प्राविधिकरीत्या एव करणीयं। तदर्थम् ECI web फलकं eci.gov.in तथा च मोबैल् मतदाता हेल्पलैन् ऐप् इति तन्त्रांशः अपि अस्ति। किं भवती वक्तुमिच्छति यत् मम नाम मतदातृसूचौ 18 वर्षपूर्तिपूर्वतः अपि नामाङ्कनं कर्तुं शक्यते स्म? आम्, एतदेव। इदम् आवेदनम् 18 वर्षाणि पूर्णानि कृत्वा एव करणीयम् इति आवश्यकं नास्ति। 17 वर्षीयाः युवानः अपि पूर्वमेव फॉर्म् 6 इति पूरयित्वा पञ्जीकरणं कर्तुं शक्नुवन्ति। अथ च 18 वर्षाणि पूर्णानि कृत्वा एव तेषां पञ्जीकरणं मतदातृसूचौ स्वतः एव अद्यतनं भविष्यति। यदि कस्यचित् नाम तत्र नास्ति तर्हि पुनः आवेदनं कर्तुम् आवश्यकम्। मित्राणि, सौम्या पूर्वमेव राष्ट्रियप्रपत्रं प्रपत्रं 6 पूरयितुं राष्ट्रियदले सम्मिलितुं च सज्जा अस्ति, अतः प्रतीक्षां न कुर्वन्तु। प्रपत्रं 6 शीघ्रमेव पूरयन्तु। परन्तु सौम्यायाः मातुः मनसि अन्यत् किमपि प्रचलति। अरे अंजो, अहं चिन्तयति आसं यत् भवती अत्र आगत्य सौम्याम् अवबोधयिष्यति। यत् इदानीं सा बुद्धिमती सञ्जाता अस्ति। परन्तु भवती च स्वस्य एव गीतगायनम् एव आरब्धवती। भो देव, एताः बालिकाः अपि उभौ एव पणस्य पक्षद्वयवत् स्तः। अहं तु वदन्ती आसं यत् अद्य मम गृहं बहवः बन्धुजनाः आगमिष्यन्ति। अहं केवलम् इच्छामि यत् सा एकम् उत्तमं बालकम् अन्विष्य विवाहं कुर्यात्। अहो पितृव्ये, कुतः आयाता इयं विवाहस्य चर्चा? अधुना तु एतया बहु किमपि कर्तव्यमस्ति। सत्यं। किं सत्यं? पितृव्ये, भवती मां शृणोतु। सौम्या प्रप्रथमम् आत्मनिर्भरा भविष्यति, तदनन्तरम् अन्या चर्चा। यदा अहं भवत्याः हस्ते कर्गलं दृष्टवती प्रसन्ना भूत्वा मया चिन्तितं यत् भवती कस्यचित् बालकस्य विवरणम् आनीतवती अस्ति। आं पितृव्ये, सम्यक् ज्ञातं। बालकस्य विवरणम् अस्ति। सः बालकः च प्रवासी भारतीयः अस्ति। किं सत्यम्? आं सत्यं पितृव्ये, परन्तु बालकः सौम्यायाः कृते नास्ति, अपि तु एतत् प्रपत्रं तस्य बालकस्य कृते अस्ति। मम भ्रातुः मित्रम् अस्ति। किन्तु एतत् प्रपत्रं किम्? फॉर्म् 6A इति। ये भारतस्य नागरिकाः विदेशेषु निवसन्ति, ये प्रवासिनः भारतीयाः इति उच्यन्ते, भारतस्य मतदातृसूचौ स्वनाम नामाङ्कनं कर्तुम् इच्छन्ति, ते अस्य प्रपत्रस्य माध्यमेन अतीव सुलभतया एतत् कार्यं कर्तुं शक्नुवन्ति। अहो एवम्, अतः प्रपत्र 6A एतस्य कृते अस्ति। अन्यदपि किमपि प्रपत्रम् अस्ति वा? आम् आं पितृव्ये, फॉर्म् 6B अपि एकं प्रपत्रमस्ति। हे, मया तु एवमेव पृष्टमासीत्। अधुना त्वम् ABCD इति मा आरभस्व। इदानीं भवत्या उक्तं चेत् तावत् शृणोतु। फॉर्म् 6B इत्यस्य माध्यमेन मतदाता स्वस्य आधार कार्ड् प्रपत्रं निर्वाचनसूच्या सह सम्बद्धं कर्तुम् आवेदनं कर्तुं शक्नोति। एतस्याः प्रक्रियायाः आनयनस्य उद्देश्यं केवलं मतदातृसूचौ सम्यक् शुद्धा च भवेत् तथा च मतदातॄणां नाम एकस्मिन् स्थाने एव भवेत्। केवलं पञ्जीकरणं करणीयं, परन्तु स्वस्य आधारपत्रस्य मतदातृसूच्या सह सम्बद्धीकरणं पूर्णतया मतदातुः इच्छा एव अस्ति। पितृव्ये, प्रथमं देशस्य ध्यानं भवेत्, तदा युक्तः वरः अपि समयेन प्राप्स्यते। मित्राणि, किं भवन्तः श्रुतवन्तः यत् अञ्जुः सौम्यां तस्याः मातरं च मतदातृसूचौ नामाङ्कनस्य विषये कथं बोधितवती? तथैव मतदातृसूचौ अपि स्वनामाङ्कनं कर्तुं शक्नुवन्ति। ECI इत्यस्य वेब्सैट् eci.gov.in इत्यत्र अथवा स्वस्य दूरभाषयन्त्रे मतदाता हेल्पलाइन् ऐप् स्थापयित्वा भवती सरलतया एतत् कर्तुं शक्नोति। इदं मोबैल् ऐप् iOS, Android इत्येतयोः द्वयोः अपि उपलभ्यते। अभी मेरे साथ युवा हैं जो इस बार फर्स्ट टाइम वोट करने जा रहे हैं। आइए जानते हैं और उनका परिचय लेते हैं। मेरा नाम मान्या गुप्ता है, मैं 19 साल की हूँ और मैं यहाँ AV नगर में रहती हूँ। तो मान्या, ये आपने रजिस्ट्रेशन करवाया है अपने वोटर ID card के लिए? मेरा रजिस्ट्रेशन हो चुका है और मेरा ID भी बन चुका है। मान्या, आपके घर पर कोई ऐसा अधिकारी आया था जिसने आपको अप्रोच करा था वोटर ID card बनवाने के लिए, या आपने कोई और प्रोसेस का सहारा लिया? हमने वोटर ID online बनाया था। प्रोसेस बहुत सिंपल है और इजी टू यूज़ है। आराम से अपनी सारी इन्फॉर्मेशन डाल सकते हो, फ़ोटो डाल सकते हो और वो जो ID है वो आपको अपने पास मिलेगा। बहुत सिंपल कर दिया और बहुत ईजी कर दिया है। आप अपने बारे में बताइए। मेरा नाम राज भाटी है और मैं 19 साल का हूँ और इस बार मैं पहली बार मतदान करने जा रहा हूँ। पहचान पत्र मैंने पाने की कोशिश की थी ऑनलाइन सर्विसेज के द्वारा, लेकिन आधार कार्ड में एक फ़ॉल्ट की वजह से अभी तक वो मिल नहीं पाया, क्योंकि अभी उसमें कुछ अपडेट करना बाकी है और मैं उसी पर काम कर रहा हूँ। इलेक्शन कमीशन की वेबसाइट पर फॉर्म नंबर 6 है जो आप ईज़िली भर सकते हैं और आपको किसी भी ऑफिस के चक्कर लगाने की ज़रूरत नहीं है। आप ईज़िली उस चीज़ को भर सकते हैं और वो घर बैठे आपकी जो चीज़ें हैं वो हो जाएंगी। क्या नहीं, मैं तो पहली बार सुन रहा हूँ इस बारे में। ये सर्विस वाकई में बहुत हेल्पफुल होगी और मैं ज़रूर उससे फॉलो करूँगा। हम बात कर रहे हैं भारत के मुख्य निर्वाचन आयुक्त श्री राजीव कुमार के साथ। जो हमारे यंग वोटर्स हैं जिनकी 18 साल की आयु पूरी होने पर जो निर्वाचन सूची में नाम लिखा सकते हैं, उनके लिए 1 जनवरी ऑफ एवरी ईयर वो एक डेट होती थी क्वालिफाइंग। अब उसको साल में 4 बार कर दिया गया, यानी हर क्वार्टर में वो वोटर बन सकते हैं। तो अगर किसी की जन्म 2 जनवरी को होती थी तो उसको 1 साल वेट करना पड़ता था वोट देने के लिए। अब हर क्वार्टर के फर्स्ट में बन सकते हैं। तो अगर सबके प्रयास से उनको 4-4 बार वोटर बनने की सुविधा दी जा रही है, और अब तो निर्वाचन आयोग ने ये भी किया है कि अगर आप 17 साल हो चुके हैं तो अगले साल के लिए एडवांस में अपना नाम का वो भर दीजिए। वोटर आपको तभी बनेंगे जब आप 18 के होंगे, लेकिन उसको हमारी मशीनरी अपने पास रखेगी प्रोसेस करके, और जिस दिन आप 18 होंगे आपको kind of a birthday gift भेज देगी एक इलेक्शन कार्ड के रूप में। लेकिन हम इतनी मेहनत कर रहे हैं आपको वोटर बनाने में, तो यंग वोटर्स का भी दायित्व है कि वो ज़रूर आएँ। और जैसे कोई भी विरोध या कोई भी समर्थन करने के लिए सोशल मीडिया पे थम्स अप करते हैं या कैंडल जलाते हैं, तो उस तरीके से कम वोटर बूथ पे आके भी अपना वोट जरूर डालें। मित्राणि, अधुना अद्यतनं प्रश्नं प्रष्टुं समयः आगतः, यः अद्यतन कार्यक्रमेण सह एव सम्बद्धः अस्ति। एतेषु किं प्रपत्रं मतदातृपञ्जीकरणार्थं नास्ति? अधुना भवन्तः विकल्पान् ध्यानेन शृण्वन्तु। फॉर्म 6A, 6B अथवा प्रपत्रं 6 इति। भवन्तः स्वोत्तराणि वाट्साप् माध्यमेन अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अङ्काः सन्ति 9999 031 950। विगताङ्कस्य प्रश्नः आसीत् मतदातृसूच्यां नाम, चित्रं च शुद्धीकरणाय पत्राचारसङ्केतं च स्थानान्तरणाय किं संख्याकम् आवेदनं पूरणीयम्? अस्य उत्तरमस्ति 8 संख्याकम् आवेदनपत्रम्। एतस्य विजेता अस्ति शीला पटेलः, मध्यप्रदेशतः। भवत्यै च नैकशः वर्धापनानि। अधुना च भवतां कृते रोचकम् इदं तथ्यं। भारतस्य मूलसंविधाने मतदाता भवितुं न्यूनतमायुः 21 वर्षम् आसीत्। 1988 वर्षे 61तमेन संविधानसंशोधनेन न्यूनतमायुः 18 वर्षाणि यावत् न्यूनीकृतं तथा च एते नवघटिताः मतदातारः 1989 वर्षे 10तमे सामान्यनिर्वाचने प्रथमं मतदानं कृतवन्तः। आसीत् खलु रुचिकरमिदं तथ्यम्। नमस्कार दोस्तों, मैं हूं आपका अपना अभिनेता पंकज त्रिपाठी। मुझे आज भी वो दिन याद है जब मेरा वोटर आईडी बना था और जब पहली बार सोच विचार कर विवेकपूर्ण होकर वोट दिया था, मतदान किया था। शूटिंग के सिलसिले में चाहे मैं कहीं भी रहूं, पर अब अपना वोट देने हमेशा सही समय पर मतदान केंद्र पहुंच जाता हूं। अतः मित्राणि, भवद्भ्यः अपेक्षते यत् भवद्भिः स्वपरिसरस्य मतदातृ जागरूकतायै अपि प्रयत्नाः करणीयाः, येन कोऽपि मतदाता त्यक्तः न भवेत्। जनान् ज्ञापयन्तु यत् तेषाम् एकं मतं देशस्य कृते प्रगतेः साधनं भवितुमर्हति, देशाय नूतनां दिशां दातुं च शक्ष्यति। हाय, मैं हूं मानव गोयल। मैं आप सभी से अपील करना चाह रहा हूं कि लाइफ में ना बहुत से काम हम पहली बार करते हैं, तो अपना पहला वोट डालने में कोई आलस ना करें। फर्स्ट टाइम वोटर्स से अपील है कि अपना पहला वोट देने में कोई चूक ना करें। आज ही अपना नाम वोटर्स लिस्ट में एनरोल करें और पहला वोट जरूर डालें। वोटर्स हेल्पलाइन ऐप डाउनलोड कर ली है, फॉर्म 6 भर के तसल्ली कर ली है। नाम वोटर लिस्ट में अब मेरा आएगा, बंदा ये बिंदास है वोट देने जाएगा। एतेन सममेव कार्यक्रमस्य समाप्तेः कालः। नमस्कारः। जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम, लोकतंत्र का सिस्टम। मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन, ऐसा नया कनेक्शन। मतदाता जंक्शन, हैशटैग मतदाता जंक्शन, Matdata junction.